ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि
तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्।
ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि
तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्।
ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्।